शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये ज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुस्साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। नूतनजलधररुचये गोपवधूटीदुकूलचूराय तस्मै कृष्णाय नमः। संसारभैरवस्य बीजाय चूडामणि कृतविदर्भवलयीकृतवास्भिः भवो भवतु भव्याय लीलाताण्डवगुण्डितः लक्ष्मीपादयुगं प्रणम्य पितरं श्रीबालकृष्णाभिधं भारद्वाजकलां बुधौ विधुमिव श्रीगौरवास्याम्बुजात् ज्ञात्वा शेषमिदं मतेन वचसा सिद्धान्तमुक्तावली गूढार्थां स्तनुते यथामति महादेव परेषां बुधे। अरे आकांक्षा यत्पदे विना यस्याननुभावगता भवेदाकांक्षा येन पदेन विना यस्य पदस्य अन्वयाननुभावकत्वं तेन पदेन सह तस्य आकांक्षेत्यर्थः। तेन पदेन सह तस्येति तत्पदविशिष्टत्वं तत्पदस्य इत्यर्थः। घटमानयेत्यत्र घटपदं विना अम्पदस्य अन्वयाननुभावकत्वात् घटपदविशिष्टत्वम् अम्पदे आकांक्षा। अत्र किमपि वक्तव्यं नास्ति। घटः कर्मत्वमित्यादौ कर्मत्वपदे घटपदवत्वं तु न आकांक्षा। किमर्थं? कर्मत्वपदे घटीया कर्मता इति शाब्दबोधाननुभावकत्वस्य घटपदविरह अप्रयुक्तत्वात्। नाम घटीया कर्मता इति यः शाब्दबोधः तस्य अभावः घटपदस्य अभावे कर्मत्वपदस्य न भवति। यतः घटः कर्मत्वमानयनं कृतिः इत्यत्र उच्यते। अतः तत्र आकांक्षा नास्ति। अत्र च अननुभावकत्वं तादृशपदपरिचायकं न तु आकांक्षा स्वरूपमित्यर्थः। नाम अंपदे घटपद अव्यवहितोत्तरत्व ज्ञानसत्त्वे ज्ञानं यदा अस्ति अंपदे घटपदं विना शाब्दबोध अजनकत्व ज्ञान विलंबेन। नाम अंपदे यदि घटपदं न स्यात् तर्हि घटीया कर्मते इति शाब्दबोधो न स्यात् इति ज्ञानस्य विलंबेन। नाम शाब्दबोध अननुभावकत्व विषयक ज्ञान विलंबेन शाब्दबोध विलंबस्य अननुभवात् शाब्दबोध अननुभावकत्वम् इति यदस्ति खलु अन्वय अननुभावकत्वम् अन्वय अननुभावकत्व ज्ञानं न कारणम्। अन्वय अननुभावकत्वं स्वरूपतः भवति चेदलम्। यदि घटपदे अंपदं न स्यात् तर्हि शाब्दबोधो न स्यात् इति केवलं वास्तविकी स्थितिरस्ति चेदलम्। तस्य ज्ञानमपेक्षते इति नास्ति। यदि तस्य ज्ञानमपेक्षते इति स्यात् तर्हि किं भवति? यदि तद् ज्ञानं न स्यात् तर्हि शाब्दबोधो न स्यात् इति वक्तव्यं भवेत्। किन्तु घटमित्यत्र घटीया कर्मता इति शाब्दबोधस्य विलम्बः शाब्दबोध अजनकत्वज्ञान विलम्बेन न भवति। यदि घटपदे अंपदं न स्यात् तर्हि शाब्दबोधो न स्यात् इति ज्ञानस्य विलम्बेन घटीया कर्मता इति शाब्दबोधस्य विलम्बस्तु नास्ति। अतः स्वरूपतः एव एतादृश अननुभावकत्वं शरीरे प्रविष्टम्, आकांक्षा शरीरे प्रविष्टं न तु तदपि। यतः किमर्थम्? आकांक्षा ज्ञानं कारणम्। यदि आकांक्षा ज्ञानं कारणं तर्हि आकांक्षा शरीरे यदि शाब्दबोध अननुभावकत्वमप्यस्ति तर्हि तस्य ज्ञानमपि कारणमिति आगच्छति। तर्हि तज्ज्ञानं यदि न स्यात् तर्हि शाब्दबोधो न स्यात् इति तत्पर्यवस्यति। किन्तु अनुभवस्तु तथा नास्ति इत्यतः किमुच्यते? अत्र च अननुभावकत्वं तादृशपदपरिचायकं न तु आकांक्षास्वरूपान्तर्गतं। तर्हि आकांक्षाज्ञाने शाब्दबोधाननुभावकत्वम् इति विषयः न भवति। तदेव अधः अपि लिखितम्। अंपदे घटपद अव्यवहितोत्तरत्वज्ञानसत्त्वे यदा अंपदे घटपद अव्यवहितोत्तरत्वम् इति ज्ञानमस्ति। अंपदं घटपदवत् अथवा अव्यवहितोत्तरत्वसम्बन्धेन अंपदं घटपदवत् इति ज्ञानसत्त्वे, नाम इदं वस्तुगत्या आकांक्षाज्ञानम् इति ज्ञानसत्त्वे अंपदे घटपदं विना घटीया कर्मतेति शाब्दबोध अजनकत्वं, नाम शाब्दबोधो न स्यात् इत्याकारक शाब्दबोध अजनकत्व ज्ञानस्य विलम्बे सति घटीया कर्मतेति शाब्दबोधस्य विलम्बः न अनुभूयते। शाब्दबोध विलम्बस्य अननुभवात् अंपदस्य घटपद अव्यवहितोत्तरत्वमेव आकांक्षा। अंपदस्य घटपदाव्यवहितोत्तरत्वमेव आकांक्षा। अंपदे घटपद ज्ञानं विना शाब्दबोध अजनकत्वं न आकांक्षा शरीरे निविष्टम्। तर्हि तत् किमर्थम् उक्तम्?
तत्पदे किं यत्पदेन विना यस्यान् अनुभावकता भवेत् इति तत्किमर्थमुक्तम् इति चेत् तदुक्तिस्तु अम्पदघटपदादीनां विशिष्य ज्ञानार्थमेव। घटपदकर्मत्वपदयोस्तु न तादृशत्वं कर्मत्वपदस्य घटीया कर्मतेति शाब्दबोध अजनकतया घटपदविरह अप्रयुक्तत्वात्। एतावदेव उपवादयतु। तर्हि तत् किं जातं? तत् परिचायकं जातं, न तु तदपि शरीरे प्रविष्टम् इति अर्थम्। यद्वा यद्वा इति किमर्थं पुनः दीर्घकर्याम् आरब्धम्? तन्वेमोऽपि जनितान्वयबोधस्थले पुनः शाब्दबोधापत्तरिति अस्वरसादाः यद्वेति। नाम यदि अंपदे घटपदवत्वज्ञानम् अंपदे घटपद अव्यवहितोत्तरत्वज्ञानम् आकांक्षा इति उच्यते, शाब्दबोधोत्तरमपि तदस्ति, तर्हि पुनः शाब्दबोधः स्यात्। अतः तदपि निवेशनीयमेव इति यद्वा। यद्वा अननुभावकत्वम् अपि आकांक्षा स्वरूपान्तर्गतम्, शाब्दबोधे तस्य स्वरूपतः एव उपयोगः, तेन जनितान्वयबोधवाक्यात् न पुनरन्वयबोधापत्तिः। किमर्थं? तत्र पुनः शाब्दबोधो न जायते इति कृत्वा न एकपदस्य अपरपदवत्वांशश्च ज्ञातः एव उपयुज्यते। एकपदे अपरपदवत्वं यत् तत् ज्ञातमुपयुज्यते, शाब्दबोधाननुभावकत्वमात्रं तु स्वरूपतः उपयुज्यते इति स्वीकर्तव्यम्। तदपि शरीरे प्रविशति, किन्तु ज्ञानत्वेन तस्य ज्ञानं नापेक्षते। नाम आकांक्षा शरीरे घटपदे अंपदवत्वम्, अंपदस्य अभावे शाब्दबोधो न स्यात् इति यत् शाब्दबोधाननुभावकत्वम् अस्ति, तत् स्वरूपतः तत् आकांक्षा शरीरे प्रविष्टं। घटपदे अंपदवत्वं तावत् ज्ञानान्तर्गततया ज्ञानविषयत्वेन ज्ञातं सत् तत् कारणं भवति इति एकस्य अंशस्य ज्ञातत्वेन उपयोगः, अपरस्य तु स्वरूपतः उपयोगः इति स्वीकर्तव्यम् इति यद्वा। तेन पदेन सह तस्य पदस्य आकांक्षा, क्रियापदेन सह कारकपदस्य आकांक्षा, क्रियापदं विना कारकपदं नान्वय अनुबोधं जनयति इति तेन तस्य आकांक्षा इति एकं जातम्। वस्तुतस्तु इत्यनेन किमुच्यते? क्रियाकारकपदानां सन्निधानम् आसत्या चरितार्थम्। क्रियाकारकपदानां वस्तुगत्या आकांक्षा नापेक्षते, प्रकृतिप्रत्ययोः आकांक्षा अपेक्षते इति वस्तुतस्तु इत्यनेन उच्यते। अत्र च एकपदे अपरपदवत्वम् अपरपद अव्यवहितोत्तरत्वम्। एकपदे अपरपदवत्वं नाम किम्? एकपदे अपरपद अव्यवहितोत्तरत्वम्। इदम् अव्यवहितत्वं नाम पूर्वमेव आगतम्, आसक्तिः खलु। तत्र च अव्यवधानांशस्य आसक्त्यैव लाभः। आसक्तेः पद अव्यवधानरूपतायाः पूर्वम् उपवर्णितत्वात्। उत्तरत्वं च क्रियाकारकपदयोर्नापेक्षितम्। उत्तरत्वम् यदस्ति क्रियाकारकपदयोः, कारकपदोत्तरमेव क्रियायाः कारणत्वं शाब्दबोधजनकत्वं, क्रियापद अव्यवहित पूर्वमेव सत् कारकपदं शाब्दबोधजनकम् इति नास्ति। पचति चैत्रः, चैत्रः पचति, यथा कथञ्चित् भवतु पौर्वापर्यं, शाब्दबोधस्तु जायते। अतः तत्र पौर्वापर्यस्य अपेक्षा किमस्ति? अव्यवधानं तु आसत्या उक्तं, तथा नास्ति अव्यवहित उत्तरत्वम् इत्युक्तं। तर्हि उत्तरत्वांशः पूर्वत्वांशः तत्र अपेक्षते, नाम क्रियाकारकपदयोर्मध्ये इति वा वक्तुं शक्यते वा इत्युक्तौ तदपि नास्ति। किमर्थम्? अव्यवहितत्वं पूर्वपत्वं च क्रियाकारकपदयोः अकिञ्चित्करम्। यदि पूर्वत्वं न स्यात् तर्हि शाब्दबोधो न स्यात्, परत्वं न स्यात् तर्हि शाब्दबोधो न स्यात् इति नास्ति। पचति चैत्रः, चैत्रः पचति, तदेव वदति। चैत्रः पचति, पचति चैत्रः इति वाक्यद्वयादप्यन्वयबोधात्। अतः किं जातं? क्रियाकारकपदयोः उत्तरत्वं न अपेक्षितम्। अतः क्रियाकारकपदयोः आकांक्षा नास्त्येव। तर्हि कयोः आकांक्षा अस्ति? प्रकृतिप्रत्ययोरेव। यतः किमस्ति अस्माकं मतं? सुप्तिङन्तं पदमिति नास्ति, शक्तं पदमित्यस्ति। शक्तं च प्रकृतिः प्रत्ययश्च। अतः प्रकृतिप्रत्ययोः यदस्ति तदेव आकांक्षा। तत्रापि अव्यवधानांशस्य आसत्या लाभात् प्रत्यये तत्रापि किमस्ति? तदपि पदमेव खलु। तर्हि पदयोः अव्यवधानम् आसक्तिः खलु, तदपि पूर्वम् आगतम्। पदयोः अव्यवधानम् आसक्तिः खलु, वर्णानां पर्यन्तं, वर्णपर्यन्तं गत्वा चिन्तितं। तत्र पदाव्यवधानम् आसक्तिः खलु, तर्हि अव्यवधानांशोऽप्यपि अत्र नापेक्षते, केवलम् उत्तरत्वं पूर्वत्वं। तर्हि
उत्तरत्वं नाम घटोत्तरत्वं कर्म अम्पदस्य अम्पदपूर्वत्वं घटपदस्य अव्यवधानमपि नापेक्षितम् अव्यवधानं तु आसक्तिः तत्रापि अन्वय अपि अव्यवधानांशस्य आसत्या लाभात् प्रत्यये प्रकृत्युत्तरत्वं रूप आकांक्षा ज्ञानं प्रत्यये प्रकृत्युत्तरत्वज्ञानं प्रकृतौ प्रत्ययपूर्वत्वज्ञानम् इत्यपि योजयितुं शक्यते कारणमित्याह वस्तुतस्त्विति परन्तु घटकर्मताबोधं प्रति घटपदोत्तर द्वितीया रूप आकांक्षा ज्ञानं कारणं तेन घटः कर्मत्वमानयनं कृतिरित्यादौ न शाब्दबोधः जातं खलु अयमेति पुत्रो राज्ञः पुरुषोपसार्यतामित्यादौ पुत्रेण सह राजपदस्य तात्पर्यग्रहसत्वात् तेनैव अन्वयबोधः पुरुषेण सह तात्पर्यग्रहे तु तेन सह अन्वयबोधः अयमेति पुत्रो राज्ञः पुरुषोपसार्यताम् राज्ञः पुरुषः अयमेति पुत्रः अपसार्यताम् इति वा अयमेति राज्ञः पुत्रः पुरुषः अपसार्यताम् इति उभयथापि वक्तुं शक्यते तर्हि तत्र तु उभयथापि अस्ति कथञ्चिदपि अतः तत्र अपेक्षते खलु आकांक्षा वक्तव्यं खलु यदि राजपद अव्यवहितोत्तरत्वं पुत्रपदस्य चेत् राजपुत्रः अयमेति पुत्रः अपसार्यताम् इति राजपुरुषयोः अव्यवहितानोत्तरत्वम् अस्ति चेत् तर्हि तत्र इति चेत् तत्र तु तात्पर्यज्ञानं तत् नियामकं भवति ननु अयमेति पुत्रो राज्ञः इत्यादौ अजनितान्वयबोधदशायां राजपदस्य पुत्रपदेन इव पुरुषपदेनापि आकांक्षा सत्वात् राज्ञः पुरुषः इत्यन्वयबोधः स्यात् यत्र राज्ञः पुत्रः इति अन्वयबोधः अपेक्षितः तत्र राज्ञः पुरुषः इत्यन्वयबोधः स्यात् अतः आकांक्षा वक्तव्या चेत् तथा नास्ति अयमेति इति तथा च राजपद पुरुषपदयोः आकांक्षायाः सत्त्वेपि तात्पर्याभावात् न तथा अन्वयबोधः इति भावः तात्पर्यं नास्ति इत्यतः तत्र अन्वयबोधः न जायते स्यादेव यदि तु तथा तात्पर्यं यदि पुरुषपदेन सह राजपदस्य अन्वयबोधः अभीप्सितः तर्हि तथा तु जायते एव भवत्येव जातं ननु पुरुषेण पुत्रेण च राजपदस्य तात्पर्यज्ञाने सत्यपि तात्पर्यज्ञानेपि पुत्रपद राजपदयोरेव यत्र एकवाक्यता निश्चयः तात्पर्यज्ञानं कथमस्ति उभयथापि अन्वयः भवतु इति अस्ति एकवाक्यता तत्र पश्यतु एकवाक्यता इत्यत्र अत्र सम्यक् उक्तम् एकवाक्यता निश्चय इति राज इति पदं पुत्रपदार्थेन अन्वयबोधेच्छया उच्चरितम् न तु पुरुषपदार्थेन अन्वयेच्छया उच्चरितमिति निश्चयकालः एकवाक्यता निश्चयः नाम इति निश्चयकाले एकवाक्यता निश्चयः यत्र एकवाक्यता निश्चयः पुरुषपद राजपदयोः एकवाक्यत्व अभावनिश्चयश्च तत्र पुरुषपदेन सह निरुक्त आकांक्षायाः सत्वात् राज्ञः पुरुषः इति बोधापत्तेः तर्हि तत्रापि आकांक्षा तु अस्ति इति चेन्न यत्पदं विना इति इत्यस्य समभिव्याहृत यत्पदं विना इत्यर्थकतया तर्हि अभीप्सितः बोधः कथमस्ति राजपदार्थान्वित राजपदार्थ प्रकारक अथवा राजपदार्थान्वित पुत्रपद विषयक बोधः अभीप्सितः तात्पर्य विषयः अतः तादृश तात्पर्य बोध तादृश शाब्दबोधः शाब्दबोध विरहः कयोः अभावे भवति यदि पुरुषपदस्य पुत्रपदस्य अभावे सति तादृश शाब्दबोध अभावः भवति अतः तत्र तयोरेव तत्र आकांक्षा अस्ति न तु पुरुषपदेन सह राज्ञः इति पदस्य इति उच्यते समभिव्याहारश्च किं यत्पदं विना इत्यस्य समभिव्याहृत यत्पदं विना इत्यर्थकतया समभिव्याहारस्याप्याकांक्षा शरीरे प्रवेशितत्वात् समभिव्याहारश्च इदं पदम् एतत्पदेन सह अन्वयं बोधयत्विति तदेव उच्यते इदं पदम् एतत्पदेन सह अन्वयं बोधयतु राजपदं पुत्रपदेन सह अन्वयं बोधयतु तात्पर्यम् अतः इदमपि आकांक्षा शरीरे प्रविशति अतः पुरुषपदेन पदार्थेन सह अन्वयबोधस्तु न सम्भवति अन्त्यतो गत्वा तत्रैव परिणश्यति प्रकृते च तद्भान अभावात् तद्घटित आकांक्षा ज्ञानाभावः इति जातम्
समभिव्याहारस्य न आकांक्षा शरीरे प्रवेशः किन्तु स्वातन्त्र्येण तद्भानं शाब्दबोधे कारणम् इत्यन्ये। इदम् आकांक्षा शरीरे न प्रविशति समभिव्याहारांशः, किन्तु तत् पृथगेव कारणं। यथा आकांक्षाज्ञानं कारणं तद्वत् समभिव्याहारज्ञानमपि कारणं भवति इति केचन वदन्ति। नव्यास्तु अर्थतात्पर्यज्ञानस्य राजपदं पुरुषविषयक विषयक राजसंसर्गक प्रतीतीच्छया उच्चरितम् इत्याकारक ज्ञानत्वादिना हेतुत्वादेव अतिप्रसंगाभावे समभिव्याहारज्ञानस्य हेतुत्वे मानाभावः। इदं समभिव्याहारज्ञानं किमपि न करोति, तात्पर्यज्ञानमेव अलम्। यदि राजपदार्थ किं राजपदं पुरुषविषयक राजसंसर्गक प्रतीतीच्छया उच्चरितम् इति यदि तात्पर्यज्ञानमस्ति तर्हि राज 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 राजान्वित नाम राज्ञः पुरुषः इति राजपुरुषविषयकशाब्दबोधः तेनैव जायते। समभिव्याहारज्ञानेन किमपि न भवति। अतः समभिव्याहारज्ञानं पृथक् कारणम् इत्यादिकम् अत्र अकिञ्चित्करं नापेक्षते इति नव्याः। निरुक्ततात्पर्यनिश्चये पूर्वोक्तसमभिव्याहारस्य पदतात्पर्यरूपस्य संशये व्यतिरेकनिश्चये वा भवत्येव शाब्दबोधः इत्याहुरित्यन्यत्र विस्तरः। निरुक्ततात्पर्यनिश्चये सत्त्वे नाम पुरुषविषयकारादसंसर्गप्रतीतीच्छया किम् उच्चरितम् इत्याकारक तात्पर्यनिश्चये सति पूर्वोक्तसमभिव्याहारस्य पदतात्पर्यस्य रूपस्य संशये व्यतिरेकनिश्चये वा नाम तादृशपदतात्पर्यज्ञानं यदस्ति तत् संशयरूपं वा व्यतिरेकनिश्चयरूपं वा यदि भवति शाब्दबोधस्तु भवति। नाम तत्र तु तात्पर्यज्ञानमस्ति इत्यतः शाब्दबोधस्तु भवत्येव। अतः इदं सर्वं तथा नापेक्षते इत्यागतम्। इदं तु बोध्यमित्यनेन किमुच्यते आकाङ्क्षालक्षणे तत्पदं तत्पदज्ञानपरं नाम यत्पदेन विना यस्यानुभावकता भवेत् तेन पदेन सह तस्य पदस्य आकाङ्क्षा इत्यत्र तत्पदं तत्पदज्ञानपरं तत्पदज्ञानम् इत्यर्थः। किमर्थं मौनिश्लोकस्थले पुनः पदं न भवति इत्यतः तत्पदज्ञानम् इति पर्यन्तं गन्तव्यम्। मौनिश्लोकानुरोधात् अत एव अध्याहृतपदेनाप्याकाङ्क्षा निर्वाहः। अध्याहृतं पदं नाम किम् अविद्यमान अश्रुतपदस्य स्मरणं खलु। वस्तुगत्या तत् पदं नास्ति। तर्हि पदं नास्ति चेत् केवलं यदि पदघटिता एव आकाङ्क्षा भवति तर्हि अध्याहृतस्थले पदं नास्ति, पदज्ञानमस्ति परं। स्वरूपतः पदं नास्ति परं पदज्ञानमस्ति, तर्हि तत्र शाब्दबोधो न स्यात्। अतः अध्याहारस्थले उपपादनार्थं ज्ञानम् आकाङ्क्षाज्ञानमेव। तत्रापि आकाङ्क्षा शरीरे यत् प्रविष्टं पदं तदपि पदज्ञानम् इति स्वीकर्तव्यम्। अध्याहारश्च नाम किम् अश्रुतपदानाम् अनुसन्धानम् अध्याहारः। अत एव सर्वापेक्षया जघन्यत्वं तस्य। किमर्थं किमपेक्षया जघन्यत्वम् आवृत्ति अनुवृत्ति अनुषङ्गापेक्षया। अग्रे आगच्छति आवृत्तिः अनुवृत्तिः अनुषङ्गः अध्याहारः इति चतुर्धा पदानां विनियोगः। तत्र अत्यन्तं गुरुभूतं किमित्युक्तौ अध्याहारः। किमर्थम् अश्रुतपदस्य अनुसन्धानम् अध्याहारः। आवृत्तिर्नाम किम् श्रुतपदस्य पुनः स्मरणं। यतः स्वस्थानस्थितस्य पुनरनुसन्धानम् आवृत्तिः। स्वस्थानस्थितस्य पुनरनुसन्धानम् आवृत्तिः। अनुषङ्गः नाम किम् नेदीयः स्थानान्तरस्थितस्य अनुसन्धानं। नेदीयः इति नेदीयस् इति सकारान्तनपुंसकलिङ्गशब्दः। नेदीयः नाम समीपस्थम् इत्यर्थः। समीपस्थं यत् स्थानान्तरस्थितं यत् पदं तस्य अनुसन्धानं। समीपस्थितं नाम उत्तरस्मिन् वाक्ये समीपस्थितपूर्वपदस्य यत् अनुसन्धानं सः अनुषङ्गः। अनुवृत्तिर्नाम दवीयः। नेदीयः इति समीपस्थं, दवीयः इति दूरे स्थितं। दवीयस् तदपि तथैव। स्थानान्तरस्थितस्य अनुसन्धानम् अनुवृत्तिः। तर्हि उत्तरत्र दूरे स्थितं उत्तरत्रं यद् वाक्यं तत् दूरे स्थितं यत् पदं यदि तस्य यद्यनुषङ्गो भवति तर्हि तत् अनुवृत्तिः इति उच्यते। सूत्रान्तर वस्तुगत्या इदं व्याकरणे बहुधा प्रयुज्यते। अनन्तरं क्वचित् तत्र ब्रह्मसूत्रेषु अपि भवति।
किन्तु ब्रह्मसूत्रेषु तथा सम्प्रदायः नास्ति यत् इदं पदं तस्मात् सूत्रात् अनुवृत्तम् इति स्फुटं नोच्यते, किन्तु तथा क्वचित् भवति। किन्तु सूत्रेषु अस्माभिः बहुधा उच्यते इदं पदं तत्र अनुषज्यते इत्यादिकं तत्र श्रूयते। इयमप्यनुवृत्तिः इदञ्च एतादृशं यद् अनुसन्धानमस्ति तत् सिंहावलोकिता मण्डूकप्लुति गङ्गास्रोतो इति त्रिधा। सिंहावलोकिता नाम किम्? अधः दत्तं। सिंहस्तु स्वगृहात् निर्गत्य दूरं गत्वा पुनः परावृत्य स्वगृहं पश्यति। दूरं गच्छति नाम किं जातं? दूरं गत्वा पश्यति। तर्हि कदाचित् पश्यति कदाचित् न पश्यति इतिवत् भवति। नाम उत्तरत्र सर्वत्र पूर्वपदं न अनुवर्तते, कदाचित् अनुवर्तते, कदाचित् न कदाचित् पूर्वत्र विद्यमानं पदम् उत्तरत्र भवति न भवति, तदेव उक्तम्। तत्वतो उत्तरत्र केषुचिद् वाक्येषु पूर्वतनपदस्य अन्वयोः नास्ति, क्वचित् उत्तरवाक्ये पूर्वतनपदस्य अन्वयः अस्ति चेत् सा सिंहावलोकिता। मण्डूकप्लुतिरित्यत्र मण्डूकप्लुतिरिति प्रायः एवं स्वीकर्तव्यं, बहु दूरेन किञ्चित् समीपे, क्वचित् भवति क्वचित् न भवति। उत्तरवाक्येषु एकत्र पूर्वपदस्य अन्वयः एकत्र नान्वयः इति पुनर्वाक्यान्तरे च तदन्वयस्तत्र मण्डूकप्लुतिः। नाम एकत्र भवति पुनः तदुत्तरं न भवति, पुनः अन्यत्र भवति। सिंहावलोकित इत्यत्र कथमस्ति इत्युक्तौ दूरं गत्वा दूरे नाम पूर्व किम् उत्तरत्र केषुचिद् वाक्येषु पूर्वतनं यदस्ति तत् क्वचित् अनुवर्तते। इदं कथमस्ति? इदमपि तथैव अस्ति, किन्तु प्रायः दूरे समीपे चेत् मण्डूकप्लुतिः इति। दवीयः नेदीयः इतिवत् चिन्तनीयमिति मन्ये। तथा स्फुटं नास्ति। गङ्गास्रोत नाम सर्वत्र भवति, उत्तरत्र सर्वत्रापि। यथा अधिकारसूत्रे अधिकारसूत्रं यद् भवति तत् सर्वत्र अनुषज्यते तद्वत् स्यात्, नाम तस्मिन् प्रकरणे सर्वत्र भवेत्। उत्तरवाक्येषु क्रमेण सर्वत्र पूर्वपदान्वयः यदि स्यात् तदा गङ्गास्रोतः इति विभागो। तौ दम्पती जग्मतुः इति सर्वत्र यथा भवति तत्र तत् गङ्गास्रोतवदनुवृत्तिः। निराकाङ्क्षत्वज्ञानस्य प्रतिबन्धकत्वं न तु आकाङ्क्षाज्ञानस्य हेतुत्वम् इति तु न सत्। नाम पूर्वोक्तरीत्या योग्यतानिश्चयः न कारणं किन्तु अयोग्यतानिश्चयस्य अभावः कारणम् इतिवत् आकाङ्क्षाज्ञानं न कारणं किन्तु निराकाङ्क्षज्ञान अभावः कारणं। तथा सति आकाङ्क्षा अभाव तद्व्याप्य पुनः पूर्वमे उक्तं यदि अभावस्य कारणत्वम् उच्यते प्रतिबन्धकत्वम् उच्यते तर्हि तावदेव न तदभाववत्ता निश्चयमुद्रिया तदभावव्याप्यवत्ता निश्चयमुद्रिया तदभावावच्छेदकधर्मदर्शननिर्धया इति त्रिधापि तत्र प्रतिबन्धकत्वं तदभावस्य कारणत्वम् इति कल्पनीयम्। तथा सत्याकाङ्क्षा अभाव तद्व्याप्य तदवच्छेदकज्ञानानां प्रतिबन्धकत्वे गौरवात् इत्यलम्। तर्हि जातम् आकाङ्क्षा। समाप्यते एकस्मिन् पाठे शुद्धखण्डः समाप्यते।